शक्र उवाच। शाकम्भर्यास्तु कवचं सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे कथय षण्मुख। स्कन्द उवाच। शक्रशाकम्भरी देव्याः कवचं सिद्धिदायकं कथयामि महाभाग शृणु सर्वशुभावहम्। अस्य श्रीशाकम्भरी कवचस्य स्कन्द ऋषिः शाकम्भरी देवता अनुष्टुप् छन्दः चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः।